बिल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारम् एकबिल्वशिवार्पणम् त्रिशाखैः बिल्वपत्रैश्च यचेन्द्रैः कोमलैः शुभैः शिवपूजां करिष्यामि एकबिल्वशिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो एकबिल्वशिवार्पणम् शालग्रामशिलाम् एकां विप्राणां जातु अर्पयेत् सोमयज्ञमहापुण्यम् एकबिल्वशिवार्पणम् दन्तिकोटिसहस्राणि अश्वमेधशतानि च कोटिकन्यामहादानम् एकबिल्वशिवार्पणम् लक्ष्म्यास्तनमुत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि एकबिल्वशिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वशिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय एकबिल्वशिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकम् अवाप्नुयात् इति श्री बिल्वाष्टकं सम्पूर्णम्।